अठारह दशक मुपतेयार परशुराम जृदं अत्रे पुत्र दया त्व तो मनसो यायाम हि दप्ताभिधो जाद शिष्य निबद्ध दन्त्री दिमना स्वस्त चरन कांतया दृष्टो भक्त तमेन हे हयमही पालेन दस्मै वरं अष्टैश्वर्य मुखान प्रदायदिदस्वेनैव जान्ते वधम सत्यं कर्तुमधार्जुनस्य च वरं दच्छक्तिमात्रानतं ब्रह्म द्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरं सञ्जातो जमदग्निदो भृगुकुले त्वं जेणुगायां हरे रामो नाम तदात्मजेष्वरज पित्रोरधासम्मदं लब्धाम्नाय गणश्चतुर्दशवया गन्धर्वराजेमनागासक्तां किल मातरां प्रतिविदुक्रोधाकुलस्याज्ञयां तातात्कसोदरै सममिमां चित्वा दशान्दात् विदुस्तेषां जीवनयोगमाभिधवरं माता च तेदाध्वरान् पित्रा मातृमुदे स्तवाहृदपियद्धेनोर्निजादाश्रमाद् प्रस्थायाध भृगोर्गिराहिमगिरावाराध्य गौरीपतिं लब्ध्वा तत्परशुं तदुक्तदनुज्छेदि महास्त्रादिकं प्राप्तो मित्रमधाकृतव्रणमुनिं प्राप्यागमस्वाश्रमम् आघेडो भगदोऽर्जुनसुरगवीसम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितपुरगतो दुर्मन्त्रिवाचा पुनर् गां क्रेतुं सजीवं न्ययुङ्क्तकुधिया तेन आभिरुन्धन्मुनिप्राणक्षेप सरोषगोहदचमूचक्रेणवल्सो शुक्रोज्जीविततातवाक्यचलितक्रोधोधसख्यासमं बिभ्रध्याध महोदरोपनिहितं चापं गुढारं चरान् आरुढ सहवाहयन्द्रुकरधं माहिष्मदीमाविशन् वाग्भिर्समदाशुषी क्षितिपदौ सम्प्रास्तु पुत्राणामयुदेन सप्तदश पिश्चाक्षौगिणीभिर्महासेनानीभिरनेकमित्रनिबहैर्व्याजृम्भिदायोधन सद्यस्त्वत्कगुढारबाणविदळन्निशेषसैन्योत्करो भीतिप्रद्रुतनष्टशिष्टतनयस्त्वामावदद्धेहया लीलावारितनर्मदा जलवलिङ्गेश श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रं निरुन्धन्नमुं चक्रे तुय्यधा वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं छिच्छितः सर्वदोषमवधि स्वगात्परं ते पदम् भूयो मर्शिदे हयात्मजगणस्ताते हे रेणुका निरीक्ष्य बहुशो घोरां प्रति वहन ध्यानाधाधस्मु अगृा विप्रद्रुह क्षत्रिया दिक्चक्रेशु कुयिघयन निक्षत्रिया मेदिनी तोज्जीवनकृन्दृपालकुलं त्रिसप्तकृत्वो जयन् सन्दर्प्याधसमन्दपञ्चकमहारक्तह्रदौघे पितॄन् यज्ञेक्ष्माप काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुं निखनिष्यतीति शमितो युद्धात्कुमारैर्भवान् नस्य शास्त्राणि मुहेन्द्रभू वृद्धि तपस्तन्वन् पुनर्मज्जिताम् गोकर्ण नाफधि सागरेण धरणीं दृष्ट्वा अर्धिदस्तावसैः ध्यादेश्वः सद्रदानलास्त्रजकितं सिंधुं श्रुवक्षेवणादुल्सार्यो धृदगेरलौ भृगुवदे मातेश संरक्षमाम्